अथ विष्णु सहस्रनाम स्तोत्रम। ओम श्री गणेशाय नमः। ओम श्री सत्यनारायणाय नमः। यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यत्न नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभविष्णवे। श्रुत्वा धर्मान् शेषेण पावनापि च सर्वशः युधिष्ठिरः शान्तनमं पुनरेवाभ्यभाषत। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कः कमर्चन्तः प्राप्नुरुयामानवाः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्च नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्मन्यस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्माधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैर्यैश्चैन्नरः सदा। परमं यो महत्तेजं परमं यो महत्तपः परमं यो महद्ब्रह्मं परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यपिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वकटकारो भूतभव्य भवत्प्रभु भूतकृत भूत भृत भूत भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंह वपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतानि धीरव्ययः सम्भवो भावनो भर्ता प्रभुः प्रभुरीश्वरः। स्वयंभू शंभुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्ट स्तविष्ठ वीरोध्रुवः। अग्रायः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतिस्त्रीककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदो प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः। अहं संवत्सरः व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपरिमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः सम्मात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः सुशिश्रवा। अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्धानुर्विश्वक्सेनो जनार्दनः। वेदो विद्व्यंगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दष्टः चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्मोघः शुचिर्हृदयः। अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः। वैद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रिय महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः। अनिर्देश्य वपुः श्रीमान् मेषात्मा महादिग्धृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमानस्तरः। अजो दुर्मशनशास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो
धामः सत्यपराक्रमः निमिषो निमिषः स्रग्विवाचस्पतिरुदारधि अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः संप्रमर्दनः अह संवर्तको वर्णिल अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्नु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छचि सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महीन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिफिविष्टः प्रकाशनः ओजस्त्योजोदितिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टक्षरो मन्द्रश्चन्द्रांशुभास्करद्युतिः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नलः कामः कामकान्तः कामः कामप्रदः प्रभु युगादिकृतयुगावर्तौ नैकमायो महायानः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधत्कृता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठान प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्धधरो धुर्यो वर्धो वायुवाहन वासुदेवो बृहद्धा अनुरादिदेव पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरवृतः महर्दिरिद्धो रिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् स्मितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशुनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धि परमः स्पष्टतुष्टः पुष्टः सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतोः सुदर्शनः काल परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावर स्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थं महाकोशं महाभोगं महाधनः अनिर्विण्णस्तविष्टभूधर्मयूपो महामखः नक्षत्रनेमि नक्षत्री क्षमक्षामः समीहनः यज्ञयुज्यो महेजस्सु क्रतुः सत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारण स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्म कृद्धर्मी सत्क्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेषु देवभृद्गुरु उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ताः कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरजित्पुरुषत्तमः विनियोजयः सत्यसन्धो दाशराः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमिति विक्रमः अम्भोनिधिरन्तरात्मा महादतिशयोऽन्तकः अजो महाहः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रीदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुखेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधर वेदः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः
भगवान् भगहानन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्य सहिष्णुर्गति सत्तमः सुधन्वा खण्डपरशुरदारुणो द्रविणप्रदः दिवि स्पृक्सव सर्वदृग्व्यासो वाचस्पतिर्योनिजः त्रिसामासामगः साम निर्वाणनं भेषजं भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः आनिवृत्ते निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः शत आनन्दो नन्द्रज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उद्दीर्णः सर्वतः चक्षुर्निशः शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिहावीरः शौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरि कामदेव कामपालः कामीकान्तः कृतागमः अनिर्देशवपु विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धन ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहवि स्तव्यः स्तवः प्रियः स्तोत्रं स्तुतिः स्तोत्तारणप्रियः पूर्णः पुरयिता पुण्यं पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयोनलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सव कः किं यत् पद्मनमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृतशीरचलशलः आमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषोदितधरः सर्वशस्त्रभूताम् अम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गृदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धन इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्नाभः सुलोचनः अर्को वासनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वर महाहृदो महाकृतो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यपावनो नीलः अमृतांशो मृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्योग्रो दुम्बरो शारुरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तैधा सप्तवाहन अमूर्तिर्नघोचिन्त्यो भयकृद्भयनाशनः अणुबृहत्कृशः स्थूलो गुणभिन्निर्गुणो महान् अधृतः स्वधृतः श्वास प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितां नमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववांश सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहोर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिर्सुरुचिर्हुद्भुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुद्भुग्भोक्ता सुखदो नैकजोग्रजः अनिर्वर्णसदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्तिभुक् स्वस्ति दक्षिणः आरौद्रः कुण्डलीचक्री विक्रम्यूर्जितशासनः शब्दादिगः शब्दशः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणे दुष्कृतिः पुण्यो दोषप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तो रूपोऽनन्तः श्रीर्जितमन्युर्भयापः चतुरस्तो गभीरात्मा विदुषो व्यादिचो दिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मार्दिर्भीमो भीमपराक्रमः अधारनिर्यो धाता पुष्पहासः प्रजाग्रह
ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञोर्यज्ञप्रतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञी यज्ञभुग्य साधनः यज्ञान्तकृत यज्ञ गुह्यमन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशपापनाशनः शङ्खभृनन्दकीचक्री शाङ्गधन्वागदाधर रथाङ्गपाणिरक्षोभ्यं रक्षोभ्यः सर्वप्रहरणायुधः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात्क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म अर्थार्थी च अर्थमाप्नुयात् कामानुवाप्नुयात् कामो प्रजार्थी प्राप्नुयात् प्रजां भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च ओचलां श्रियमाप्नोति श्रेयः प्राप्नोत्युत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगोदितमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गाणतित्रत्याशु पुरुषः पुरुषोत्तमं स्वन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाशयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्ममृत्युजराव्याधिभयं नैव उपजायते इमं विस्तवं धीयानः श्रद्धाभक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौ स्वचन्द्रार्क नक्षत्रा खं दिशो भूर्महो दधि वासुदेवस्य वीर्येण विधृतानि महात्मनः सुरासुरगन्धर्वः सहेशोरगराक्षसं जगद्वशे वर्तेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृते वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमानामाचारः प्रथमं परिकल्पते आचारप्रभुः धर्मो धर्मस्य प्रभुरचित ऋषयः पितरो देवाः महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यकेशः त्रिलोकान्यवाप्य भूतात्मा भुङ्के विश्वभुग्व्ययः इमं विस्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वमेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रतां संहितायाः अनुशासनिके पर्वणि भीष्मयुधिष्ठिर संवादे श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रम् हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत् ओं विष्णवे नमः।